ॐ अज्ञानतिमिरन्धस्य ज्ञानञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपादाय गौरपृष्ठाय भूतले श्रीमते भक्तिप्रमोदाय पुरीगोस्वामीति नामिने। नमो विष्णुपादाय राधिकायै प्रियात्मने श्रीमद्भक्तिवेदान्त नारायण इति नामिने। नमो विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिसिद्धान्त सरस्वती इति नामिने। नमो गौरकिशोराय साक्षात् वैराग्यमूर्तये विप्रलम्बरसाम्बोधे पादाम्बुजाय ते नमः। नमो भक्तिविनोदाय सच्चिदानन्दनामिने गौरशक्तिस्वरूपाय रूपानुगवराय ते गौराविर्भावभूमस्त्वं निर्देशत सज्जनप्रिया वैष्णवसार्वभौम श्रीजगन्नाथाय ते नमः। वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो महावदन्याय कृष्णप्रेमप्रदायते कृष्णाय कृष्णचैतन्य नामने गौरतुष्वे नमः। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमोऽस्तुते। तप्त काञ्चन गौरांगी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। श्रीकृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौरभक्तवृंद। हरे कृष्णा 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 हरे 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 राम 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 हरे हरे। अथ श्रीमद्भगवद्गीता महात्म्यम्। गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णुपदं वाप्नोति भयशोकादिविवर्जितः। गीताध्ययनशीलस्य प्राणयां परस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सुकृद्गीताम्भसि स्नानं संसारमलंनाशनम्। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः। या स्वयं पद्मनाभस्य मुखपद्मादिनि निःसृतः।
भारतामृतं सर्वस्वं विष्णुर्वक्त्रदानिसृतम् गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावो दुग्धा गोपालनन्दना पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महे सर्वोपनिषदो गावो दुग्धा गोपालनन्दना पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत् अतः श्रीमद्भगवद्गीता प्रथमोऽध्यायः धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे संवेतायुयुत्सवः मामकः पाण्डवश्चैव किम् अकुर्वत् सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतं पाण्डुपुत्राणाम् आचार्यमहतीं च मुं व्यूढं द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरमहेश्वासा भीमा अर्जुनस्मायुधि युयुधानो विराटश्च द्रुपदश्च महारथा दृष्टकेतुश्च चेकिताना काशीराजश्च वीरवान् पुरजितकुन्तीभोजश्च शैब्यश्च नरपुङ्गवान् युधामन्युश्च विक्रान्ता उत्तमौजश्च वीरवान् सुभद्रो द्रौपद्यश्च सर्व एव महारथा अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तमा नायक मम सैन्यस्य संज्ञार्थं तान् ब्रूमिति भवान् भीष्मश्च कर्णश्च कृपयश्च समितिञ्जय अश्वत्थामा विकर्णश्च सोमदत्तिर्जयद्रथा अन्ये च भवाशूरा मदर्थे त्यक्त्वा जीवता नानाशास्त्रप्रहारणा सर्वयुद्धविशारदा अपर्याप्तं तद् अस्माकं बलं भीष्मविरक्षितं पर्याप्तं तव इदम् एतेषां बलं भीमविरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मम् एव विरक्षन्तु भवन्तः सर्व एव हि तस्या सञ्जनं हर्षं कुरु वृद्धः पितामहः सिंहनादविनादुच्चै शङ्खं दद्मौ प्रतापवान् तथा शङ्खश्च भैर्यश्च पनवानका गोमुखः सह सेव्यभिहयन्तः सशब्दस्तुमुलोऽभवत् तथा श्वेतिर्हैर्युक्ते महति स्यन्दने स्थितो माधवः पाण्डवश्चैव दिव्यशङ्खो प्रदम्मतो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जया पौण्ड्रं दद्मो महाशङ्खं भीमकर्मो वृकोदरा
अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ कश्यश्च परमेश्वरः शिखण्डी च महारथा धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजिता द्रुपदो द्रौपदेयश्च सर्वशः पृथ्वीपते सौभद्रश्च महाबाहु शङ्खदद्मुः पृथक् पृथक् सा घोषो धातराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथ्वीं चैव तुमुलो अभयानुनादयन् अथा व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजा प्रवर्तते शास्त्रसम्पाते धनुरुद्यम्य पाण्डवा ऋषिकेशं तदा वाक्यम् इदम् आह महीपते अर्जुनोवाचः सैन्योरुभयोर्मध्ये रथं स्थापयाम्यच्युता यावदेतान् निरीक्षयं योद्धुकाममवस्थितान् कैर्मया सह योद्धयम् अस्मिन् रणसमुद्यमे योत्समानम् अवीक्षयं ये एते अत्र समागता धातराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवा सञ्जय उवाचः एवम् उक्तो ऋषिकेशो गुडाकेशन् भारत सैन्योरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्र पश्य स्थितान् पार्थ पितॄन् अथा पितामहान् आचार्यान् मौद्गल्यं वृतन् पुत्रान् पौत्रं सखींस्तथा श्वाशुरान् सुहृदश्चैव सैन्योरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परावेष्टितो विशदन् इदम् अब्रवीत् अर्जुन उवाच दृष्ट्वैमां स्वजनान् कृष्ण युयुत्सून् समवस्थितान् सिद्धन्ति मम गात्राणि मुखं च परिशुष्यति वेपुतश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृष्टहस्ता त्वक् चैव परिधायते न च शोकं मे अवस्थितुं भ्रमतेव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न चे श्रेयो अनुपश्यामि हत्वा स्वजनं महवे न काङ्क्षसे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगे जीवेतेन वा येषाम् अर्थे काङ्क्षितं नो राज्यं भोगः सुखानि च ते मे अवस्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्य पितृपुत्रस् तथैव च पितामहः मातोल्य श्वशुरा पौत्रः शालः सम्बन्धिनस्तथा एतान् न हन्तुम् इच्छामि घ्नन्तुम् अपि मधुसूदन अपि त्रैलोक्यराजस्य हेतु किन्नु मही कृते
निहत्य धातराष्ट्रना का प्रीतिः स्वाजनार्दन पापमेवाश्रयदस्मान् हत्वैतान् अतातिना तस्मान्नार्हर वयं हन्तुं धातराष्ट्रन् सबान्धवान् स्वजनं हि कथं हत्वा सुखिना स्याम माधव यद्यापि एते न पश्यन्ति लोभोपहातः चेतसा कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयम् अस्माभिः पापद् अस्मन् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद् वीर्जनार्दन कुलक्षय प्रणश्यन्ति कुलधर्मः सनातनः धर्मे नष्टे कुलं कृष्ण अधर्मो अभिभवयति उत अधर्म अभिभावत् कृष्ण प्रदूषयन्ति कुलस्त्रिया स्त्रीषु दुष्टासु वर्ष्णये जायेति वर्णशङ्करा शङ्करो नरकायेव कुलघननां कुलस्य च पतन्ति पितरो हि येषां लुप्तपिण्डोकक्रिया दोषैरेतैः कुलघनानां वर्णसङ्करकारकः उत्सादयन्ते जातिधर्मः कुलधर्मश्च शाश्वतः उत्सननकुलधर्माणां मानुष्याणां जनार्दन नरके नियतं वासो भवतीति अनुशुश्रमम् अहो बट महत् पापं कर्तुं व्यवसिता वयं यद् राज्यसुखलोभेन हन्तुं स्वजनम् उद्यतः यदि माम् अप्रतीकारम् अशस्त्रशस्त्रपाणया धातराष्ट्रः रणे हन्योस्तन्मे क्षेमत्रं भवेत् संजय उवाच एवमुक्तवर्जुनः सङ्ख्ये रथोपस्थुपवासिता विसर्ज्य शरं चापं शोकसंविघ्नमानसा इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सैन्यदर्शनं नाम प्रथमोऽध्यायः। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सैन्यदर्शनं नाम प्रथमोऽध्यायः। द्वितीयोऽध्यायः सांख्ययोगः। संजय उवाच तं तथा कृपाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्तव कश्मलमिदं विषम्य समुपस्थितम् आनर्च्य जुष्टमस्वर्गयम् आकीर्तिकरमर्जुन। क्लिब्यमासमागमापार्थ नैतत्त्वयि उपपद्यते क्षुद्रं हृदयं दौर्बल्यं त्वत्तिष्ठ परन्तप। अर्जुन उवाच कथं भीष्म अहं सङ्ख्ये द्रोणं च मधुसूदन
इषुभिः प्रतियोत्स्यामि पूजार्ह वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि लोके। हत्वार्थकामास्तु गुरूनिहेव भुञ्जीय भोगान् हृदि प्रदिग्धान्। न चैतद्विद्मः कत्रं नो गरीययो यद्वा जयेम यदि वा नो जयेयुः। यान् एव हत्वा न जीविषां ते अवस्थिता प्रमुखे धातराष्ट्रः। कार्पण्यदोषोपातस्वभावः पृच्छामि त्वां धर्मसमूढचेतः। यश्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वं प्रपन्नम्। न हि प्रपश्यामि ममापुपद्यया यशोकम् उच्छोषणम् इन्द्रियाणाम्। अवापि भूमम् असपत्नं हृदं राज्यं सुराणाम् अपि च आधिपत्यम्। सञ्जय उवाच एवम् उक्त्वा ऋषिकेशं गुडाकेश परान्तप नायोथस्य इति गोविन्दम् उक्त्वा तूष्णीं बभावुः। तम् उवाच ऋषिकेशः प्रहसन् इव भारत सैन्योरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यान् अनवशोच्यस्त्वं प्रज्ञां वदं च भाषसे। गतासून् अगतासूं च नानुशोचन्ति पण्डिताः। न तव एवाहं जातु नाशं न त्वं नेमे जनाधिपः। न चैव न भविष्यामः सर्वे वयम् अतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्ते धीरस्तत्र न मुह्यति। मात्रस्पर्शस्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायनो अनित्य तां तितिक्षस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षवा समदुःखसुखं धीरं सोऽमृत्यत्वा कल्पते। नासतो विद्यतो भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्तव अन्योस्तत्त्वादर्शिभिः। अविनाशी तु तद्विधि येन सर्वमिदं ततं विनाशम् अव्ययस्य न काचित् कर्तुमर्हति। अन्तवन्तम् इमे देहा नित्यसुप्तः शरीरिणः अनाशिनो अप्रमेयस्य तस्माद्युध्यस्व भारत। ये इनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन्नायं भूत्वा भवितो वा न भूयः। अजो नित्यः शाश्वतो अयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं येनमजम् अव्ययम्
कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वशंसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो अपराणि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्ति आपो न शोषयति मारुतः अच्छेद्योऽयम् अदायोऽयम् अक्लेद्यो अशोष्य एव च नित्यः सर्वगतस्थाणु अचिलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकारोऽयम् उच्यते तस्मादेवं विदित्वैनं नानुशोचितुम् अर्हसि अथ चैनं नित्यं जातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुम् अर्हसि जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्माद् अपरिहार्यर्थे न त्वं शोचितुम् अर्हसि अव्यक्तानि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनानेव तत्र का परदेवना आश्चर्यवत् पश्यति कश्चित् एनाम् आश्चर्यवद् वदति तथैव चान्यः आश्चर्यवत् चैनमन्यः शृणोति श्रुत्वापि न वेद न चैव कश्चित् देहि नित्यम् अवध्येयोऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुम् अर्हसि स्वधर्मम् अपि च वीक्षया न विकम्पितुम् अर्हसि धर्माधियुद्धश्रेयो अन्यः क्षत्रियस्य न विद्यते यदृच्छया चोपापनं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियः पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वम् इमं धर्मं सङ्ग्रामं न करिष्यसि तथा स्वधर्मं कीर्तिं च हित्वा पापम् अवापयस्यसि अकीर्तितं चापि भूतानि कथयिष्यन्ति ते अव्ययम् सम्भावितस्य च कीर्तिः मरणाद् अतिरिच्यते भयाद्रणाद् उपारतं मम्स्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यशस्वी लाघवम् अवाच्य वदंश्च बाहुं वदिष्यन्ति तवाहिताः निन्दस्तव समर्थयं ततो दुःखतरं नु किम् हतो वा प्राप्यसि स्वर्गं हित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चया सुखदुःखे समाकृत्वा लाभो लाभो जय जयो ततो युद्धाय युजयस्व नैवं पापम् अवापयस्यसि एषा ते अभिहिता सांख्ये बुद्धिर्योग तव इमां शृणु
बुद्धया युक्तो यया पार्थ कर्मबन्धं परिहायस्यसि नेहाभिकर्मो नाशो अस्ति प्रत्यवायो न विद्यते स्वल्पम् अपि यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकः कुरु नन्दन बहुशाखा हि अनन्तश्च बुद्धायो अव्ययसायिना याम् इमां पुष्पितां वाचं प्रवदन्ते अविपश्चिताः वेदवादरता पार्थ नान्यदस्तीति वादिनः कामात्मना स्वर्गपरा जन्मकर्मफलप्रदं क्रियाविशेषबहुला भोग ऐश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया परतचेतसां व्यवसायात्मिका बुद्धिः समधौ न विधयते त्रैगुण्यविषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थितो निर्योगक्षेम आत्मवान् यावन् अर्थे उदापाने सर्वतः सम्प्लुतोदके तावन् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भू मा ते संगोऽस्तु कर्मणि योगस्थितः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्धि असिद्ध्यौ समो भूत्वा समत्वं योग उच्यते दूरेण हि आवरं कर्मः बुद्धियोगाद् धनञ्जय बुद्धौ शरणम् अन्विच्छः कर्पणः फलहेतवः बुद्धियुक्तो जहातिह उभे सुकृतदुष्कृते तस्माद् योगया युजस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्तः पदं गच्छन्ति अनामयम् यदा ते मोहकलीलं बुद्धिर्व्यतिर्यशयति तदा गन्तासि निर्वेदं श्रोतयस्य श्रुतस्य च श्रुतिविपृतिपन्ना ते यदा स्थास्यति निश्चला समाधौ अचला बुद्धिः तदा योगम् अवापस्यसि अर्जुनोवाचः स्थितिप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितिदिः किं प्रभाषे किमासीत् व्रजेत् किम् श्रीभगवानुवाचः प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येव आत्मना तुष्टः स्थितप्रज्ञस्तदुच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतः स्पृहा वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते
यः सर्वत्रानिभिः स्नेहः तत्तत्प्राप्य शुभं शुभं नाभिनन्दन्ति न द्वेष्टति तस्य प्रज्ञा प्रतिष्ठता। यदा संहरते चायं कुर्मो अङ्गानि वै सर्वशः इन्द्रियाणि इन्द्रियानर्थवः तस्य प्राज्ञा प्रतिष्ठता। विषया विनिवर्तन्ते निहारस्य देहिना रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेया पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः। तानि सर्वाणि संयम्य युक्तासीत मत्परा वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठता। ध्यायतो विषयान् पुंसः संगस्तेषु उपजायते संगसञ्जायते कामः कामात् क्रोधविजायते क्रोधात् भवति सम्मोहः सम्मोहः स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषविमुक्तयस्तु विषयान् इन्द्रियश्चरन् आत्मवश्यैर्विद्धेयात्मा प्रसादम् अधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिः अयुक्तस्य न च युक्तस्य भावना न च भावयत शान्तिः अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो अनुविधीयते तद् अस्य हरति प्रज्ञानं वायुर्नावमिवाम्भसि। तस्माद् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियानर्थभ्य तस्य प्राज्ञा प्रतिष्ठता। या निशा सर्वभूतानां तस्यां जागृति संयमी यास्यां जागृति भूतानि सा निशा पश्यतो मुनेः। अपूर्यमनम् अचल प्रतिष्ठं समुद्रम् आप प्रोशन्ति यद्वत् तद्वद् कामयं प्रविशन्ति सर्वे सा शान्तिमाप्नोति न कामकामी। विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहा निर्ममो निहङ्कारः सा शान्तिमधिगच्छति। एषा ब्रह्मणि स्थितिः पार्थः नैनं प्राप्य विमुह्यति स्थित्वा स्वयम् अन्तकाले अपि ब्रह्मनिर्वाणं रक्षति। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच
जयसि चेत् कर्मण्यस्ते मता बुद्धिर्जनार्दन। तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिमोहयसीव मे। तदेकं वद निश्चित्तया येन श्रेयम् आप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्येनां कर्मयोगेन योगिनाम्। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषो आश्नुते। न च सन्न्यासनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठति अकर्मकृत्। कार्यति हि अवशः कर्म सर्वा प्रकृतिजनैर्गुणैः। कर्म इन्द्रियाणि संयम्य या आस्ते मनसा स्मरन्। इन्द्रियार्थं विमूढात्मा मिथ्याचारः स उच्यते। यस्तविन्द्रियाणि मनसा नियम आरभते अर्जुन। कर्मेन्द्रियः कर्मयोगम् आसक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म जयायो हि अकर्मणा। शरीर यत्रापि चाते न प्रसिद्धेत कर्मणा। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः। अनेन प्रसविष्यध्वमेश वो अस्ति इष्टकामधु। देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेया परं वाप्यस्यथा। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभावितः। तैर्दत्तान् अपराधेभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टाशिना सन्तो मुच्यन्ते सर्वकिल्बिषा। भुञ्जते ते तव अघं पापा ये पच्यन्ति आत्मकारणात्। अन्नाद् भवन्ति भूतानि पर्जन्याद् अन्नसम्भवा। यज्ञाद् भवति पर्जन्यो यज्ञः कर्म समुद्भवा। कर्म ब्रह्मोद्भवं विद्धि ब्रह्म अक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति यः। अघायु इन्द्रियारामो मोघं पार्थ स जीवति। यस्तव आत्मरतिरेव स्याद् आत्मतृप्तश्च मानवः। आत्मनि एव च सन्तुष्टस्तस्य कार्यं न विद्यते।
नैव तस्य कृतेनार्थो न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिद् अर्थव्यपाश्रया। तस्माद् आसक्तः सततं कार्यं कर्म समाचर। आसक्तो हि आचरं कर्म परम् आपनोति पुरुषः। कर्मण एव हि संसिद्धिम् आस्थिता जनकाधयः। लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुम् अर्हसि। यद् यद् आचरति श्रेष्ठस्तत्तदेवातरो जनः। से यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तवाप्तव्यं वर्त एव च कर्मणि। यदि अहं न वर्तेयं जातु कर्माणि अतीन्द्रितः मम वर्तमानो वर्तन्ते मनुष्यः पार्थ सर्वशः। उत्सीद्योरिमे लोका न कुर्जं कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्याम् इमः प्रजः। सक्तः कर्मण्ये विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस तथा सक्तश्चिकीर्षुर्लोकसङ्ग्रहम्। न बुद्धिभेदं जनेयेद अज्ञानं कर्मसङ्गिनां योजयेत सर्वकर्माणि विद्वान् युक्तः समाचरन्। प्रकृते क्रियमाणानि गुणः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहम् इति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतिगुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्णविन्न विचालये। मयि सर्वाणि कर्माणि सन्न्यासेऽध्यात्मचेतसा निराशो निर्ममो भूत्वा युध्यस्व विगतज्वरः। ये मे मताम् इदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धान्वितो अनुसूयन्तो मुच्यन्ति ते अपि कर्मभिः। ये ते एतद् अभ्यासयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञा विमूढांस्तान् विधि नष्टान् चेतसः। सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानर्वाणपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितो तयोर्न वशमगच्छेत् तौ हि अस्य परिपन्थितो। तयोर्न वशम् अगच्छेत् तौ हि अस्य परिपन्थिनो। श्रेयान् सधर्मो विगुणः परधर्मास्वनुष्ठितात् स्वधर्मनिधनं श्रेया
परधर्मो भयावहः। अर्जुन उवाच अथा केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छन् अपि वार्ष्णेय बलाद् इव नियोजितः। श्रीभगवानुवाच काम एष क्रोध एष रजोगुणसमुद्भवः महाशनो महापाप्मा विधीनम् इह वैरिणाम्। धूमेनाव्रियते वह्निर्यथा दृश्यो मलिन च यथोल्बलेनावृतो गर्भस्तथा तेनादम् आवृतम्। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यं वैरिणा कामरूपेण कौन्तेय दुष्पूरेणानलेन च। इन्द्रियाणि मनोबुद्धिर्स्याधिष्ठानमुच्यते एतैर्विमोह्य इति एष ज्ञानमावृतदेहिनाम्। तस्मात् त्वम् इन्द्रियाणि आदौ नियमः भरतर्षभः पापमानं प्रजाह्येनं ज्ञानविज्ञाननाशनम्। इन्द्रियाणि पराणि अहोरिन्द्रियाभ्यः परमं मनः मनस्तु परा बुद्धिर्बुद्धिर्या परतस्तु सः। एवं बुद्धेः परं बुद्ध्वा संस्थाभ्य आत्मनम् आत्मना जहि शत्रुं महाबाहो कामरूपदुरासदम्। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। चतुर्थोऽध्यायः ज्ञानयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवान् अहम् अव्ययम् विवस्वान् मनवे प्राह मनोदीक्ष्वा कवे अब्रवीत्। एवं परम्परा प्राप्तम् इमं राजर्षयो विदो सकालनेह महतः योगो नष्टः परन्तप। सा एवायं मया ते अद्य योगः प्रोक्तः पुरातनः भक्तोऽस्मि मे सखा चेति रहस्यं हि एतदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परम जन्म विवस्वतः कथम् एतद्विजानीयाम् त्वमाद्यो प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेदथा परन्तप। अजोऽपि सन् अव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत
अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्रणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नेति मामिति सोऽर्जुनः। वीतरागभयक्रोधा मनमया माम उपाश्रिताः बहवो ज्ञानतपसा पूतमद्भावमागतः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्तमानुवर्तन्ते मनुष्यः पार्थ सर्वशः। काङ्क्षन्तः कर्मणा सिद्धिं यजन्त इह देवतः क्षिप्रं हि मानुष्ये लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्ततारमपि मां विधि अकर्ततारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो अभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतम्। किं कर्म किम् अकर्मेति कव्योऽपि अत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्ष्यसि अशुभात्। कर्मणो हि अपि बोद्धव्यं च विकर्मणा अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् कर्माणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराशयः कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यता चित्तात्मा त्यक्त्वा सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन् नाप्नोति किल्बिषम्। यदिच्छया लाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानवसितचेतसः यज्ञयाचरतः कर्म समग्रं प्रवलीयते। ब्रह्मार्पणं ब्रह्महविर्ब्रह्म अग्नौ ब्रह्मणाहुतं ब्रह्म एव गन्तव्यं ब्रह्म कर्म समाधिना। देवम् एवापरे यज्ञं योगिनः पर्युपासते
ब्रह्मणाग्नौ अपरे यज्ञं यज्ञेनैव उपजोहवति श्रोत्रादीनीन्द्रियाणि अन्ये संयम अग्निषु जुह्वति शब्दादीन् विषयान्ये इन्द्रियाग्निषु जुह्वति सर्वेन्द्रियाकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञश्च यतयः संशिष्टव्रतः अपाने जुह्वति प्राणानं प्राणे अपानं तथा परे प्राणपानगतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहारः प्राणानां प्राणेषु जुह्वति सर्वे अपि एते यज्ञविधो यज्ञाशपिता कल्मषः यज्ञाशिष्टामृतभुजो यान्ति ब्रह्म सनातनम् नायं लोको अस्ति अयज्ञस्य कुतो अन्य कुरु सत्तमा एवं बहुविधा यज्ञा विदिता ब्रह्मणो मुखे कर्मजान् विधितं सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञात् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञानं परिसमाप्यते तद्विधि परनिपातेन परिप्रश्नेन सेव्यया उपदेक्षयन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि अशेषानि द्रक्ष्यासि आत्मनो अथो मयि अपि चेदसि पापेभ्यः सर्वे भयपापकृततमः सर्वं ज्ञानफलावेनैव वृजीनां सन्त्रयिष्यसि यथा यदांसि समधोऽग्निर्भस्मात् कुरुते अर्जुन ज्ञानयज्ञनि सर्वकर्माणि भस्मात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिम् अचिरेण गच्छति अज्ञश्च श्रद्धाधानश्च संशयात्मा विनश्यति नायं लोको अस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मद्ज्ञानसम्भूतं हृत्स्थं ज्ञानसीनात्मनः छित्त्वैनैव संशयं योगमाविति उत्तिष्ठ भारत तस्माद् अज्ञानसम्भूतं
हितस्थं ज्ञानसिनात्मनः चित्वेनेम संशयं योगमतिष्ठोत्तिष्ठ भारत। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोगो नाम चतुर्थोऽध्यायः। पंचमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासं कर्माणां कृष्ण पुनर्योगं च संशसि यच्छ्रेयायतायोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासः कर्मयोगश्च निःश्रेयस्य करवुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यं सन्न्यासी यो न द्वेष्यति न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बान्धवप्रमुच्यते। सांख्ययोगो पृथक् बालाः प्रवदन्ति न पण्डिताः एकमव्यवस्थिताः सम्यक् उभयोर्विन्दते फलम्। यत् सांख्ये प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासः तु महाबाहो दुःखम् आप्तुम् अयोग्यतः योगयुक्तो मुनिर्ब्रह्मा न चिरेण अधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्यते तत्त्ववित् पश्यन् श्रवणं स्पर्शन् जिघ्राणन् अश्नन् गच्छन् स्वपन् अश्वसन् प्रलपन् विसृजन् गृहम् उन्मिषन् निमिषन्नपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोतु यः लिप्यते न स पापेन पद्मपत्रमविवाम्भसा। कायेन मनसा बुद्धया कैवल्येन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वा आत्मा शुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यासयस्ते सुखं वशी नवद्वारे पुरे देहि नैव कुर्वन्न कारयन्। न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभो न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। नादत्ते कश्चित् पापं न चैव सुकृतं विभो
अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तदज्ञानं येषां नाशितम् आत्मनः तेषाम् अदित्यावज्ज्ञानं प्रकाशयति तत्परम्। तद्बुद्धयस्तद् आत्मनः तन्निष्ठास्तत्परायणः गच्छन्ति पुनरावृत्तिं ज्ञाननिर्धूतकल्मषः। विद्या विनयः सम्पन्ने ब्राह्मणे गविहस्तनि शुनि चैव शवपाके च पंडितः समदर्शिनः। इहेव तैर्जितः सर्गो येषां सम्यक् स्थितं मनः निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थितः। न प्रहर्षेत प्रियं प्राप्य नोद्विजेत प्राप्य च प्रियं स्थिरबुद्धिः असमं मूढो ब्रह्मविद् ब्रह्मणि स्थितः। बाह्यस्पर्शेषु असक्तात्मा विन्दयति आत्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् आश्नुते। ये हि संस्पर्शजा भोगा दुःखयोन्या एव ते आद्यन्तवन्तः कौन्तेय नातेषु रमते बुधा। शक्नोति हैव यः सोढुं प्राक् शरीरविमुक्षणात् कामक्रोधभवं वेगं स युक्तः स सुखी नरः। योऽन्तः सुखो अन्तरारांस्तथान्तरज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतमधिगच्छति। लभन्ते ब्रह्मनिर्वाणं ऋषयाशीनकल्मषः छिन्नद्वैधा यतात्मनः सर्वभूतहिते रतः। कामक्रोधविमुक्तानां यतीनां यत् चेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम्। स्पर्शान् कृत्वा बहिर्बाह्यं चक्षु च एव अन्तरे भ्रुवो परनापानो समो कृत्वा नासाभ्यन्तरे चारिणौ। यथा इन्द्रिया मनोबुद्धिर्मुनिर्मोक्षपरायणः विगत्य इच्छा भय क्रोधो या सदा मुक्त एव सः। भोक्ताराम यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे संन्यासयोगो नाम पंचमो अध्यायः। षष्ठो अध्यायः ध्यानयोगः। श्रीभगवानुवाच अनाश्रितः करं फलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निर्गणैर्न चाक्रिया।
यं संन्यासमिति प्राहुर्योगं तं विधि पाण्डव। नाहि संन्यासतः संकल्पो योगी भवति कश्चन। आरुरुक्षयो मनिर्योगं कर्म कारणमुच्यते। योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हीने इन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते। उद्धरेद् आत्मनं न आत्मनम् आस्वादयेत्। आत्म एव हि आत्मनो बन्धुरात्मा एव रिपुरात्मनः। बन्धुरात्मा आत्मनस्तस्य येन आत्मा एव आत्मनः जितः। अनात्मनस्तु शत्रुत्वे वर्तते आत्मा एव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मान अपमानयोः। ज्ञानविज्ञानतृप्तात्मा कुटस्थतो विजितेन्द्रियः। युक्ता इति उच्यते योगी समलोष्ठस्मकाञ्चनः। सुहृन्मित्रार्युदासीनः मध्यस्थद्वेषय बन्धुषु। साधुषु अपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जित सततम् आत्मनं रहसि स्थितः। एकाकी यत् चित्तात्मा निराशीरपरिग्रहः। शुचो देशे प्रतिष्ठाप्य स्थिरम् आसनम् आत्मनः। नाति उच्चरितं नाति नीचं चेलाजिन्कुशोत्तरम्। तत्रैकघ्रां मनः कृत्वा यच्चेतेन्द्रियः क्रियः। उपविश्यासने युञ्जन् योगमात्मविशुद्धये। सममं काय शिरोग्रीवं धारयन् अचलं स्थिरः। सम्प्रेक्ष्य नासिकाग्रं स्वां दिशश्चानवलोकयन्। प्रसन्नात्मा विगतभिः ब्रह्मचारी व्रते स्थितः। मनः संयममतचित्तो युक्त आसीत् मत्परः। युञ्जनम् एवं सदा आत्मनं योगी नियतमानसः। शान्तिं निर्वाणं परमं मत्संस्थामधिगच्छति। नात्यशनतस्तु योगो स्थितिः न चैकात्मनश्नतः। न चाति स्वप्नशीलस्य जाग्रतो नैव च अर्जुन। युक्ताहारविहारस्य युक्तचेष्टयस्य कर्मसु युक्तस्वप्नवाबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तमात्मनि एव अवितिष्ठते। निःस्पृहा सर्वकामेभ्यो युक्ता इत्युच्यते तदा। यथा दीपो निवातस्थितो नेङ्गतो सोपमा स्मृता।
योगिनो यत् चित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मनं पश्यन्नात्मनि तुष्यति सुखम् आत्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेति यत्र न चैवैवं स्थितश्चलति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचल्यते तं विद्याद् दुःखसंयोगवियोगं योगसंजनितं सा निश्चयेन योक्तव्यो योगानर्विण्णचेतसा सङ्कल्पप्रभवान् काममस्त्यक्त्वा सर्वान् शेषतः मनसीन्द्रियैव ग्रामं विनियम्य समन्तता शनैः शनैरुपारामेत् बुद्ध्या धृतिकृत्या आत्मा संस्थां मनः कृत्वा न किञ्चिदविचिन्तयेत् यतो यतो निश्चलति मनश्च चञ्चलमस्थिरं ततस्ततो नियमयेत आत्मनि एव वशं नयेत् प्रशान्तमनसं हि येनं योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जननम् एवं सदा आत्मनां योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम् अत्यन्तं सुखम् आश्नुते सर्वभूतस्थम् आत्मनं सर्वभूतानि च आत्मनि ईक्षयते योगयुक्तात्मा सर्वत्र समुदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि सा च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजते कात्मस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपम्येन सर्वत्र सममं पश्यति यो अर्जुन सुखं वा यदि वा दुःखं सा योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्ता सम्येन मधुसूदन एतस्यां न पश्यामि चञ्चलत्वात् स्थितं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाथि बलवत् दृढम् तस्याहं निग्रहं मन्ये वायुरेव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयात्मना योगो दुष्प्राप्य इति मे मतिः वश्यात्मना तु यतता शक्यो वाप्तुम् उपायतः
अर्जुनुवाचः अयतिः श्रद्धयोपेतो योगचलितमानसः अप्राप्य योगसंसिद्धिं कामगतिं कृष्ण गच्छति। कच्चिन्नो भयं विभ्रष्टच्छिन्नाभ्रम इव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि। एतन्मे संशयं कृष्ण छेत्तुम् अर्हसि अशेषतः त्वदन्ये संशयस्य छेतः न हि उपपद्यते। श्रीभगवानुवाचः पार्थ नैवेव नामुत्र विनाशस्य तस्य विद्यते नाहि कल्याणं कृतं कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वतीः समः शुचीनां श्रीमतां गेहे योगभ्रष्टविजायते। अथवा योगिनामिव कुले भवति धीमाताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्। तत्रातं बुद्धिसंयोगं लभते पौर्वादेहिकं यत् ते च ततो भूयः संसिद्धौ कुरु नन्दनन्। पूर्वाभ्यासेन तेनेव ह्रियते हि अवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते। प्रयत्नाद् यतमानस्तु योगी संशुद्ध किल्बिषा अनेकजन्म संसिद्धि ततो याति परमागतिम्। तपस्वी भयो अधिको योगी ज्ञानी भयोऽपि मतोऽधिकः कर्मभिश्च अधिको योगी तस्माद् योगी भवार्जुन। योगिनामपि सर्वेषां मद्गतेनानन्तरात्मना श्रद्धावान् भजते यो मां सेमे युक्ततमो मतः। इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ध्यानयोगो नाम षष्ठोऽध्यायः।